त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मा पापसंहारम् एकबिल्वं शिवार्पणम् त्रिजन्म पापसंहारम् एकबिल्वं शिवार्पणम् त्रिशाखैर्बिल्वपत्रश्च अच्छिद्रैः कोमलैः शुभाय तव पूजां करिष्यामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् काशीक्षेत्रनिवासं च कालभैरवर्शनं काशीक्षेत्रनिवासं च कालभैरवर्शनं प्रयगे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम् तुलसीबिल्वनिर्गुण्डे जम्बीरामलङ्कं तथा पञ्चबिल्वामिति ख्यातम् एकबिल्वं शिवार्पणम् टाटाकं धननिक्षेपं ब्रह्मस्थापनमेवाच कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् नान्तिकोटिसहस्राणि अश्वमेधाशतानि च कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् एकं च बिल्वपत्रं यः शङ्कराय निवेदयत् सर्वपापविनिर्मुक्तः शिवलोकं स गच्छति। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मा पापसंहारम् एकबिल्वं शिवार्पणम् त्रिजन्म पापसंहारम् एकबिल्वं शिवार्पणम् त्रिशाखैर्बिल्वपत्रश्च अच्छिद्रैः कोमलैः शुभाय तव पूजां करिष्यामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् काशीक्षेत्रनिवासं च कालभैरवर्शनं काशीक्षेत्रनिवासं च कालभैरवर्शनं प्रयगे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम् तुलसीबिल्वनिर्गुण्डे जम्बीरामलङ्कं तथा पञ्चबिल्वामिति ख्यातम् एकबिल्वं शिवार्पणम् टाटाकं धननिक्षेपं ब्रह्मस्थापनमेवाच कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् नान्तिकोटिसहस्राणि अश्वमेधाशतानि च कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् एकं च
बिल्वपत्रं यः शङ्कराय निवेदयत् सर्वपापविनिर्मुक्तः शिवलोकं स गच्छति। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मा पापसंहारम् एकबिल्वं शिवार्पणम् त्रिजन्म पापसंहारम् एकबिल्वं शिवार्पणम् त्रिशाखैर्बिल्वपत्रैश्च अच्छिद्रैः कोमलैः शुभाय तव पूजां करिष्यामि एकबिल्वं शिवार्पणम्। दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम्। काशीक्षेत्रनिवासं च कालभैरवर्शनम् काशीक्षेत्रनिवासं च कालभैरवर्शनम् प्रयगे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम् तुलसीबिल्वनिर्गुण्डे जम्बीरामलङ्कं तथा पञ्चबिल्वामिति ख्यातम् एकबिल्वं शिवार्पणम्। टाटाकं धननिक्षेपं ब्रह्मस्थापनमेवाच कोटिकन्या महादानम् एकबिल्वं शिवार्पणम्। कोटिकन्या महादानम् एकबिल्वं शिवार्पणम्। दाण्डिकोटिसहस्राणि अश्वमेधाशतानि च कोटिकन्या महादानम् एकबिल्वं शिवार्पणम्। एकं च बिल्वपत्रं यः शङ्कराय निवेदयत् सर्वपापविनिर्मुक्तः शिवलोकं स गच्छति। ॐ शान्ति। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मा पापसंहारम् एकबिल्वं शिवार्पणम् त्रिजन्म पापसंहारम् एकबिल्वं शिवार्पणम्। त्रिशाखैर्बिल्वपत्रैश्च अच्छिद्रैः कोमलैः शुभाय तव पूजां करिष्यामि एकबिल्वं शिवार्पणम्। दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम्। काशीक्षेत्रनिवासं च कालभैरवर्शनम् काशीक्षेत्रनिवासं च कालभैरवर्शनम् प्रयगे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम् तुलसीबिल्वनिर्गुण्डे जम्बीरामलङ्कं तथा पञ्चबिल्वामिति ख्यातम् एकबिल्वं शिवार्पणम्। टाटाकं धननिक्षेपं ब्रह्मस्थापनमेवाच कोटिकन्या महादानम्
एकबिल्वं शिवार्पणम् कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् दान्तिकोटिसहस्राणि अश्वमेधाशतानि च कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् एकं च बिल्वपत्रं यः शङ्कराय निवेदयत् सर्वपापविनिर्मुक्तः शिवलोकं स गच्छति। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मा पापसंहारम् एकबिल्वं शिवार्पणम् त्रिजन्म पापसंहारम् एकबिल्वं शिवार्पणम् त्रिशाखैर्बिल्वपत्रैश्च अच्छिद्रैः कोमलैः शुभाय तव पूजां करिष्यामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् काशीक्षेत्रनिवासं च कालभैरवर्शनम् काशीक्षेत्रनिवासं च कालभैरवर्शनम् प्रयगे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम् तुलसीबिल्वनिर्गुण्डे जम्बीरामलङ्कं तथा पञ्चबिल्वामिति ख्यातम् एकबिल्वं शिवार्पणम् टाटाकं धननिक्षेपं ब्रह्मस्थापनमेवाच एकं बिल्वं कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् दान्तिकोटिसहस्राणि अश्वमेधाशतानि च कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् एकं च बिल्वपत्रं यः शङ्कराय निवेदयत् सर्वपापविनिर्मुक्तः शिवलोकं स गच्छति। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मा पापसंहारम् एकबिल्वं शिवार्पणम् त्रिजन्म पापसंहारम् एकबिल्वं शिवार्पणम् त्रिशाखैर्बिल्वपत्रैश्च अच्छिद्रैः कोमलैः शुभाय तव पूजां करिष्यामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् काशीक्षेत्रनिवासं च कालभैरवर्शनम् काशीक्षेत्रनिवासं च कालभैरवर्शनम् प्रयगे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम् तुलसीबिल्वनिर्गुण्डे जम्बीरामलङ्कं तथा पञ्चबिल्वामिति ख्यातम् एकबिल्वं शिवार्पणम्
ताटाकं धननिक्षेपं ब्रह्मस्थापनमेवाच्छा कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् नान्तिकोटिसहस्राणि अश्वमेधाशतानि च कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् एकं च बिल्वपत्रं यः शङ्कराय निवेदयत् सर्वपापविनिर्मुक्तः शिवलोकं स गच्छति। ॐ शान्ति। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणम् त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणम् त्रिशाखैर्बिल्वपत्रैश्च अच्छिद्रैः कोमलैः शुभाय तव पूजां करिष्यामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् काशीक्षेत्रनिवासं च कालभैरवर्शनं काशीक्षेत्रनिवासं च कालभैरवर्शनं प्रयगे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम् तुलसीबिल्वनिर्गुण्डे जम्बीरामलङ्कं तथा पञ्चबिल्वामिति ख्यातम् एकबिल्वं शिवार्पणम् ताटाकं धननिक्षेपं ब्रह्मस्थापनमेवाच्छा कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् नान्तिकोटिसहस्राणि अश्वमेधाशतानि च कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् एकं च बिल्वपत्रं यः शङ्कराय निवेदयत् सर्वपापविनिर्मुक्तः शिवलोकं स गच्छति। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणम् त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणम् त्रिशाखैर्बिल्वपत्रैश्च अच्छिद्रैः कोमलैः शुभाय तव पूजां करिष्यामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् काशीक्षेत्रनिवासं च
कालभैरवर्शनं काशीक्षेत्रे निवासं च कालभैरवर्शनं प्रयगे माधवं दृष्ट्वा एकबिल्वं शिवार्पणं तुलसीबिल्वनिर्गुण्डे जम्बीरामलङ्कं तथा पञ्चबिल्वामिति ख्यातम् एकबिल्वं शिवार्पणं टाटाकं धननिक्षेपं ब्रह्मस्थापनमेवाच कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् नान्तिकोटिसहस्राणि अश्वमेधाशतानि च कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् एकं च बिल्वपत्रं यः शङ्कराय निवेदयत् सर्वपापविनिर्मुक्तः शिवलोकं स गच्छति। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मा पापसंहारम् एकबिल्वं शिवार्पणं त्रिजन्म पापसंहारम् एकबिल्वं शिवार्पणम् त्रिशाखैर्बिल्वपत्रैश्च अच्छिद्रैः कोमलैः शुभाय तव पूजां करिष्यामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् काशीक्षेत्रे निवासं च कालभैरवर्शनं काशीक्षेत्रे निवासं च कालभैरवर्शनं प्रयगे माधवं दृष्ट्वा एकबिल्वं शिवार्पणं तुलसीबिल्वनिर्गुण्डे जम्बीरामलङ्कं तथा पञ्चबिल्वामिति ख्यातम् एकबिल्वं शिवार्पणं टाटाकं धननिक्षेपं ब्रह्मस्थापनमेवाच कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् नान्तिकोटिसहस्राणि अश्वमेधाशतानि च कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् एकं च बिल्वपत्रं यः शङ्कराय निवेदयत् सर्वपापविनिर्मुक्तः शिवलोकं स गच्छति। ॐ शान्ति। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मा पापसंहारम् एकबिल्वं शिवार्पणं त्रिजन्म पापसंहारम् एकबिल्वं शिवार्पणम् त्रिशाखैर्बिल्वपत्रैश्च अच्छिद्रैः कोमलैः शुभाय तव पूजां करिष्यामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पाप
काशीक्षेत्रनिवासं च कालभैरवर्शनं काशीक्षेत्रनिवासं च कालभैरवर्शनं प्रयगे माधवं दृष्ट्वा एकबिल्वं शिवार्पणं तुलसीबिल्वनिर्गुण्डे जम्बीरामलङ्कं तथा पञ्चबिल्वामिति ख्यातम् एकबिल्वं शिवार्पणं ताटाकं धननिक्षेपं ब्रह्मस्थापनमेवाच कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् दान्तिकोटिसहस्राणि अश्वमेधाशतानि च कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् एकं च बिल्वपत्रं यः शङ्कराय निवेदयत् सर्वपापविनिर्मुक्तः शिवलोकं स गच्छति। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मा पापसंहारम् एकबिल्वं शिवार्पणं त्रिजन्म पापसंहारम् एकबिल्वं शिवार्पणं त्रिशाखैर्बिल्वपत्रैश्च अच्छिद्रैः कोमलैः शुभाय तव पूजां करिष्यामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् काशीक्षेत्रनिवासं च कालभैरवर्शनं काशीक्षेत्रनिवासं च कालभैरवर्शनं प्रयगे माधवं दृष्ट्वा एकबिल्वं शिवार्पणं तुलसीबिल्वनिर्गुण्डे जम्बीरामलङ्कं तथा पञ्चबिल्वामिति ख्यातम् एकबिल्वं शिवार्पणं ताटाकं धननिक्षेपं ब्रह्मस्थापनमेवाच कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् दान्तिकोटिसहस्राणि अश्वमेधाशतानि च कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् एकं च बिल्वपत्रं यः शङ्कराय निवेदयत् सर्वपापविनिर्मुक्तः शिवलोकं स गच्छति। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मा पापसंहारम् एकबिल्वं शिवार्पणं त्रिजन्म पापसंहारम् एकबिल्वं शिवार्पणं त्रिशाखैर्बिल्वपत्रैश्च अच्छिद्रैः कोमलैः शुभाय तव पूजां करिष्यामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम्
पापसंहारम् एकबिल्वं शिवार्पणम् काशीक्षेत्रनिवासं च कालभैरवर्शनम् काशीक्षेत्रनिवासं च कालभैरवर्शनम् प्रयगे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम् तुलसीबिल्वनिर्गुण्डे जम्बीरामलङ्कं तथा पञ्चबिल्वामिति ख्यातम् एकबिल्वं शिवार्पणम् ताटाकं धननिक्षेपं ब्रह्मस्थापनमेवाच कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् दान्तिकोटिसहस्राणि अश्वमेधाशतानि च कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् एकं च बिल्वपत्रं यः शङ्कराय निवेदयत् सर्वपापविनिर्मुक्तः शिवलोकं स गच्छति। ॐ शान्ति। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मा पापसंहारम् एकबिल्वं शिवार्पणम् त्रिजन्मा पापसंहारम् एकबिल्वं शिवार्पणम् त्रिशाखैर्बिल्वपत्रैश्च अच्छिद्रैः कोमलैः शुभाय तव पूजां करिष्यामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् काशीक्षेत्रनिवासं च कालभैरवर्शनम् काशीक्षेत्रनिवासं च कालभैरवर्शनम् प्रयगे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम् तुलसीबिल्वनिर्गुण्डे जम्बीरामलङ्कं तथा पञ्चबिल्वामिति ख्यातम् एकबिल्वं शिवार्पणम् ताटाकं धननिक्षेपं ब्रह्मस्थापनमेवाच कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् दान्तिकोटिसहस्राणि अश्वमेधाशतानि च कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् एकं च बिल्वपत्रं यः शङ्कराय निवेदयत् सर्वपापविनिर्मुक्तः शिवलोकं स गच्छति। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मा पापसंहारम् एकबिल्वं शिवार्पणम् त्रिजन्मा पापसंहारम् एकबिल्वं शिवार्पणम्
त्रिशाखैर्बिल्वपत्रैश्च अच्छिद्रैः कोमलैः शुभाय तव पूजां करिष्यामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् काशीक्षेत्रनिवासं च कालभैरवर्शनं काशीक्षेत्रनिवासं च कालभैरवर्शनं प्रयगे माधवं दृष्ट्वा एकबिल्वं शिवार्पणं तुलसीबिल्वनिर्गुण्डे जम्बीरामलङ्कं तथा पञ्चबिल्वामिति ख्यातम् एकबिल्वं शिवार्पणम् टाटाकं धननिक्षेपं ब्रह्मस्थापनमेवाच एकं बिल्वं कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् दाण्डिकोटिसहस्राणि अश्वमेधाशतानि च कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् एकं च बिल्वपत्रं यः शङ्कराय निवेदयत् सर्वपापविनिर्मुक्तः शिवलोकं स गच्छति त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मा पापसंहारम् एकबिल्वं शिवार्पणम् त्रिजन्म पापसंहारम् एकबिल्वं शिवार्पणम् त्रिशाखैर्बिल्वपत्रैश्च अच्छिद्रैः कोमलैः शुभाय तव पूजां करिष्यामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् काशीक्षेत्रनिवासं च कालभैरवर्शनं काशीक्षेत्रनिवासं च कालभैरवर्शनं प्रयगे माधवं दृष्ट्वा एकबिल्वं शिवार्पणं तुलसीबिल्वनिर्गुण्डे जम्बीरामलङ्कं तथा पञ्चबिल्वामिति ख्यातम् एकबिल्वं शिवार्पणम् टाटाकं धननिक्षेपं ब्रह्मस्थापनमेवाच एकं बिल्वं कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् दाण्डिकोटिसहस्राणि अश्वमेधाशतानि च कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् एकं च बिल्वपत्रं यः शङ्कराय निवेदयत् सर्वपापविनिर्मुक्तः शिवलोकं स गच्छति ॐ शान्ति।
त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मा पापसंहारम् एकबिल्वं शिवार्पणम् त्रिजन्म पापसंहारम् एकबिल्वं शिवार्पणम् त्रिशाखैर्बिल्वपत्रैश्च अच्छिद्रैः कोमलैः शुभाय तव पूजां करिष्यामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् काशीक्षेत्रे निवासं च कालभैरवर्षनं काशीक्षेत्रे निवासं च कालभैरवर्षनं प्रयगे माधवं दृष्ट्वा एकबिल्वं शिवार्पणं तुलसीबिल्वनिर्गुण्डे जम्बीरामलङ्कं तथा पञ्चबिल्वामिति ख्यातम् एकबिल्वं शिवार्पणम् टाटाकं धननिक्षेपं ब्रह्मस्थापनमेवाच एकं बिल्वं कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् दान्तिकोटिसहस्राणि अश्वमेधाशतानि च कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् एकं च बिल्वपत्रं यः शङ्कराय निवेदयत् सर्वपापविनिर्मुक्तः शिवलोकं स गच्छति। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मा पापसंहारम् एकबिल्वं शिवार्पणम् त्रिजन्म पापसंहारम् एकबिल्वं शिवार्पणम् त्रिशाखैर्बिल्वपत्रैश्च अच्छिद्रैः कोमलैः शुभाय तव पूजां करिष्यामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् काशीक्षेत्रे निवासं च कालभैरवर्षनं काशीक्षेत्रे निवासं च कालभैरवर्षनं प्रयगे माधवं दृष्ट्वा एकबिल्वं शिवार्पणं तुलसीबिल्वनिर्गुण्डे जम्बीरामलङ्कं तथा पञ्चबिल्वामिति ख्यातम् एकबिल्वं शिवार्पणम् टाटाकं धननिक्षेपं ब्रह्मस्थापनमेवाच एकं बिल्वं कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् दान्तिकोटिसहस्राणि अश्वमेधाशतानि च कोटिकन्या महादानम् एकबिल्वं शिवार्पणम्
एकं च बिल्वपत्रं यः शङ्कराय निवेदयेत् सर्वपापविनिर्मुक्तः शिवलोकं स गच्छति। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मा पापसंहारम् एकबिल्वं शिवार्पणम् त्रिजन्म पापसंहारम् एकबिल्वं शिवार्पणम् त्रिशाखैर्बिल्वपत्रैश्च अच्छिद्रैः कोमलैः शुभाय तव पूजां करिष्यामि एकबिल्वं शिवार्पणम्। दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम्। काशीक्षेत्रे निवासं च कालभैरवर्शनं काशीक्षेत्रे निवासं च कालभैरवर्शनं प्रयगे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम् तुलसीबिल्वनिर्गुण्डे जम्बीरामलङ्कं तथा पञ्चबिल्वामिति ख्यातम् एकबिल्वं शिवार्पणम्। टाटाकं धननिक्षेपं ब्रह्मस्थापनमेवाच कोटिकन्या महादानम् एकबिल्वं शिवार्पणम्। कोटिकन्या महादानम् एकबिल्वं शिवार्पणम्। दान्तिकोटिसहस्राणि अश्वमेधाशतानि च कोटिकन्या महादानम् एकबिल्वं शिवार्पणम्। एकं च बिल्वपत्रं यः शङ्कराय निवेदयेत् सर्वपापविनिर्मुक्तः शिवलोकं स गच्छति।